महति आचार्यस्य गमने कदाचिन्मुक्तिदायकं काशीक्षेत्रं प्रति सः गौर्यामार्गेत शङ्करम् अन्त्यवेशधरं दृष्ट्वा गच्छ गच्छेति चाब्रवीत्। शङ्करस्योऽपि चाण्डालः तं पुनः प्राह शङ्करम् अन्नमयादन्नमयम् अथवा चैतन्यमेव चैतन्यात् यतिवरा दूरीकर्तुं वाञ्छसि किं ब्रूहि गच्छ गच्छेति। किं गङ्गाम्बुनिबिम्बितेऽम्बरमणौ चाण्डालवाटीपयः पूरे चान्तरमस्ति काञ्चनघटी मृत्कुम्भयोर्वाम्बरे प्रत्यग्वस्तुनि निस्तरङ्गसहजा नन्दावबोधाम्बुदौ विप्रोऽयं श्वपचोऽयमित्यपि महान् कोऽयं विभेदभ्रमः। जागृत्स्वप्नसुषुप्तिषु स्फुटतरा या संविदुज्जृम्भते या ब्रह्मादिपिपीलिकान्ततनुषु प्रोता जगत्साक्षिणी सैवाहं न च दृश्यवस्त्वितदृढा प्रज्ञापि यस्यास्ति चेत् चाण्डालोऽस्तु चतुर्द्विजोऽस्तु गुरुरित्येषा मनीषा मम। ब्रह्मैवाहमिदं जगच्च सकलं चिन्मात्रविस्तारितं सर्वं चैतदविद्यया त्रिगुणया शेषं मया कल्पितम् इत्थं यस्य दृढामतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु चतुर्द्विजोऽस्तु गुरुरित्येषा मनीषा मम। शश्वन्नश्वरमेव विश्वमखिलं निश्चित्य वाचा गुरो नित्यं ब्रह्म निरन्तरं विमृशता निर्व्याजशान्तात्मना भूतं भावि च दुष्कृतं प्रदहता संविन्मये पावके प्रारब्धाय समर्पितं स्ववपुरित्येषा मनीषा मम। यातिर्यं नरदेवताभिरहमित्यन्तस्फुटा गृह्यते यद्भासा हृदयाक्षदेहविषया भान्तिस्वतो चेतनाः तां भास्येऽपि हि तार्कमण्डलनिभां स्फूर्तिं सदा भावयन् योगी निर्वृतमानसो हि गुरुरित्येषा मनीषा मम। यत्सौख्याम्बुदिलेशलेशत इमे शक्रादयो निर्वृता यच्चित्ते नितरां प्रशान्तकलने लब्ध्वा मुनिर्निर्वृतः यस्मिन्नित्यसुखाम्बुदौ गलितधीर्ब्रह्मैव न ब्रह्मविद् यः कच्चित् स सुरेन्द्रवन्दितपदो नूनं मनीषा मम। ओमिति शङ्कराचार्यविरचितं मनीषा पञ्चकं सम्पूर्णम्। धन्यवादः।